श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रतन्त्रयन्त्र औषधविष आभिचार अस्त्रशस्त्राणि श्त्र, संहार संहार आयुर्वर्धय मृत्योर्मोचय मोचयः शत्रुन्नाशय नाशयः ॐ नमो भगवते सुदर्शनाय ॐ प्रौं ह्रीं रं दीप्ते ज्वालापरीताय सर्वदिक्षोभणकराय हुं फट् परब्रह्मणे परं ज्योतिषे स्वाहा ॐ नमो भगवते सुदर्शनाय ॐ नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय सर्वरोगप्रशमनाय कर्मबन्धविमोचनाय पादाधिमत्स्यपर्यन्तं वातजनितरोगान् पित्तजनितरोगान् श्लेष्माजनितरोगान् धातसङ्गलिगोद्भवनानाविकाररोगान् नाशाय नाशायः प्रशमयः प्रशमयः आरोग्यं देहि देहि ॐ सहस्रार हुं फट् स्वाहा